अथ भूषणसारे नञर्थनिर्णयः। तत्र भूषणसारः अथ नञर्थमाह नञ्समासे च अपरस्य प्राधान्यात् सर्वनामता आरोपितत्वं नञ् द्योत्यं न ह्यसोऽप्यतिसर्ववत्। नञ्समासे अपरस्य उत्तरपदार्थस्य प्राधान्यात् सर्वनामता सिद्ध्यतीति शेषः। अत एव आरोपितत्वमेव नञ् द्योत्यमिति अभ्युपेयम् इति शेषः। अयं भावः असर्वः इत्यादौ आरोपितः सर्व इत्यर्थे सर्वशब्दस्य प्राधान्यवत् प्राधान्यस्य अबाधात् सर्वनामता सिद्ध्यति। अन्यथा अतिसर्व इत्यत्रैव सा न स्यात्। घटो नास्तीत्यादौ अभावविषयकबोधे तस्य विशेष्यतायाः एव दर्शनात्। अस्मद्रीत्या च स आर्थो बोधो मानसः तथा च असर्वस्मै इत्याद्य असिद्धिप्रसङ्गो नेति। अत्र च आरोपितत्वम् आरोपविषयत्वम् आरोपमात्रे मात्रमर्थो आरोपमात्रम् अर्थो विषयत्वं तु संसर्ग इति निष्कर्षः। द्योत्यक्त्वोक्तिर्निपादानां द्योतकत्वम् अभिप्रेत्य कारिकायाः अर्थप्रतिपादनं नञ् समासे च अपरस्य प्राधान्यात् अपरस्य नाम उत्तरपदस्य प्राधान्यात् सर्वनामता स्यात्। नञः सर्वनाम्ना समासे सति समस्तस्य पदस्य सर्वनामत्वं भविष्यति। तत्र कारणं किम्? आरोपितत्वं नञः इति नञः निपातस्य नञ् इति निपातः तस्य अर्थः अभावः इति स्वीक्रियते तर्हि तदनन्तरं सर्वशब्देन समासः तर्हि न सर्वः असर्वः। एवं तर्हि असर्वशब्दे सर्वशब्दस्य प्राधान्यं न स्यात् पूर्वपदस्य प्राधान्यात्। अभावस्य प्राधान्यं तर्हि अथवा भेदस्य प्राधान्यं तर्हि असर्वशब्दस्य सर्वनामत्वं न स्यात्। सर्वनामत्वं न स्यात् तर्हि सर्वनामकार्याणि न भविष्यन्ति। सर्वशब्दस्य चतुर्थी विभक्तौ सर्वस्मै इति भवति। तद्वत् असर्वः इत्यस्य चतुर्थी विभक्तौ असर्वस्मै इति इष्टं। परन्तु यदि तत्र नञ् इत्यस्य अभावः अर्थं स्वीकृत्य समासः क्रियते तर्हि उत्तरपदस्य परपदस्य अर्थात् उत्तरपदस्य प्राधान्यं न स्यात्। परपदस्य प्राधान्यार्थम् उत्तरपदस्य भिन्नत्वमपि अर्थः स्वीकर्तव्यः। अतः किं भवति किं स्वीकर्तव्यम्? आरोपितत्वं नञर्थः स्वीकर्तव्यः। एवञ्च असर्व इत्यत्र आरोपितसर्वत्वान् आरोपितसर्वत्वान् यथा अब्राह्मणः इत्यस्य आरोपितब्राह्मणत्वान् इत्यर्थः। एवञ्च वस्तुतः आरोपितत्व ब्राह्मण इत्यर्थः ब्राह्मणशब्दस्य। एवञ्च ब्राह्मणशब्दस्य यथा ब्राह्मणत्वविशिष्टः अर्थः भवति ब्राह्मणः इति अर्थः भवति तद्वत् आरोपितब्राह्मणत्वान् अपि ब्राह्मणः। तत्र समासे एवं भवति। नञ् तु तात्पर्यग्राहकः द्योतकः। अतः असर्व इति समासे
नन्यर्थः न प्रधानं, परन्तु उत्तरपदार्थः ब्राह्मणशब्दस्य सर्वशब्दस्य इत्यादि उत्तरपदस्य अर्थः प्रधानम्। आरोपितब्राह्मणस्य आरोपितसर्वस्य प्राधान्यं भवति। एवञ्च आरोपितत्वमेव नञ् द्योत्यम्। आरोपितत्वं नञ् द्योत्यं स्वीकर्तव्यम्, अभ्युपेयमिति तत्र कारिकायाः अर्थः। नञ् आरोपितत्वं नञ् द्योत्यम् अभ्युपेयं स्वीकर्तव्यम्। अत एव न हि असः अपि अतिसर्ववत्। अतिसर्वशब्दे सर्वम् अतिक्रान्तः अतिसर्वः। तत्र सर्वशब्दस्य अर्थः अप्रधानम्, अतः सर्वनामत्वं नास्ति। अतिसर्वाय इत्येव चतुर्थी विभक्तौ, कस्मात् सर्वनामत्वं नास्ति इत्यनेन सर्वनामकार्यम् अपि नास्ति। परन्तु अतिसर्ववत् न असर्वशब्दः। असर्वशब्दः उत्तरपदार्थप्रधाने एव, कारणं तत्र नञ् द्योत्यः अर्थः आरोपितत्वम्। एवञ्च आरोपितत्वमपि उत्तरपदे अर्थत्वेन स्वीक्रियते। आरोपितत्व ब्राह्मणत्वं तर्हि अब्राह्मणः, आरोपित सर्वत्वम् अस्ति तर्हि असर्वः इति तत्र नञ् अकार इति रूपेण न लोपो नञः इति नकारस्य लोपेन अकारः अस्ति नञ्। तेन सर्वशब्दे आरोपितत्वमपि द्योत्यते इत्येव आशयः। असर्वः इत्यादौ आरोपितः सर्वः इत्यर्थे सर्वशब्दस्य प्राधान्याबाधात्, प्राधान्यस्य बाधः नास्ति, सर्वशब्दस्य प्राधान्यम् अस्त्येव। अतः असर्वः इत्यस्य सर्वनामत्वं सिद्ध्यति। अन्यथा अतिसर्वः इत्यत्रैव सा न स्यात्। अतिसर्वः इत्यत्र सर्वनामता नास्ति। सर्वशब्दस्य उत्तरपदभूतस्य सर्वशब्दस्य अर्थस्य प्राधान्याभावात्। खडो नास्ति इत्यादौ अभावविषयकबोधे तस्य विशेष्यताया एव दर्शनात्। खडो नास्ति इत्यत्र अभावविषयकः शब्दबोधः, तत्र अभावस्य प्राधान्यम्, अभावस्य विशेष्यतया अन्वयः भवति। एवञ्च खडो नास्ति इत्यत्र यत्र समासः नास्ति, पृथक् प्रयोगः भवति, खडः नास्ति, तत्र असुधातोः अर्थः सत्ता भवति। एवञ्च खडः आश्रयः, एवञ्च खडाश्रयकः, खडाश्रयिका या सत्ता तस्याः अभावः एव खडो नास्ति इत्यस्य अर्थः। एवञ्च सत्तायाः, धात्वर्थसत्तायाः अभावः, अभावः तत्र नञ् द्योत्यः। अस्मद्रीत्या च स आर्थो बोधो बाणसः। एवञ्च आर्थः बोधः अस्ति अभावस्य, यत्र असर्वः इत्यादि स्थले, अब्राह्मणः इत्यादि स्थले आरोपितब्राह्मणत्ववान् इत्यर्थः, आरोपितसर्वत्ववान् इत्यर्थः अस्ति चेदपि तत्र सर्वभिन्नः इति, तद्वत् ब्राह्मणभिन्नः इति अर्थः। सादृश अर्थः एतस्मादर्थात् जातः। प्रथमं तु आरोपितब्राह्मणत्ववान् इत्येव अर्थः भवति समासशक्त्या। तदनन्तरमेव मानसकल्पना अस्ति, एवञ्च भिन्नः इति, ब्राह्मणभिन्नः इति अर्थः। तथा च असर्वस्मै इत्यादि
तथा च असर्वस्मै इत्यादि असिद्धिप्रसङ्गः न इति। अन्यथा असर्वस्मै इति चतुर्थ्यां स्मायादेशः न स्यात्, सर्वनामत्वं न भवति तर्हि। एवञ्च उत्तरपदार्थप्राधान्यं शासनीयं, तेनैव तत्र सर्वनामत्वं तत्पुरुषे उत्तरपदार्थस्य प्राधान्यं, नञ्समासः अपि तद्वदेव। एवञ्च उत्तरपदार्थस्य प्राधान्यात् तत्र सर्वनामत्वं सेत्स्यति। अतः नञः पृथक् अर्थबोधः नास्ति, अभावः इत्येव अर्थः नास्ति, आरोपित्वमेव अर्थः इति अस्माकं मतिः। अत्र च आरोपितत्वम् आरोपविषयत्वं, म्हणजे ब्राह्मणे कथम् आरोपितत्वं, कथं ब्राह्मणः एवम् अभावेन सम्बध्यते, तर्हि सः वस्तुतः ब्राह्मणभिन्नः भवति वयं जानीमः, परन्तु तस्मिन् ब्राह्मणत्वम् आरोप्यते। एवञ्च आरोपणस्य विषयः भवति, एवञ्च आरोपितत्वम् आरोपविषयत्वम्, आरोपमात्रम् अर्थो विषयत्वं तु संसर्ग इति निष्कर्षः। तत्र आरोपमात्रम् एव अर्थः, विषयत्वं तु संसर्गः, संसर्गः विषयः, आरोपस्य विषयः। एवञ्च अब्राह्मणः इत्यत्र ब्राह्मणशब्दे आरोपः, आरोपस्य विषयः ब्राह्मणः, एवञ्च तत्र संसर्गः विषयः इति, आरोपस्य विषयः संसर्गः, आरोपस्य विषयः ब्राह्मणः इति, तत्र विषयत्वं संसर्गः। द्योत्यत्वोक्तिर्निपातानां द्योतकत्वम् अभिप्रेत्य, अत्र नञ्द्योत्यम् इत्युक्तम्, आरोपितत्वं नञ्द्योत्यं। कस्मात् द्योत्यम् इत्युक्तं? द्योत्यत्वोक्तिः निपातानां द्योतकत्वम् अभिप्रेत्य, निपाताः द्योतकाः इति पक्षः, तादृशपक्षं स्वीकृत्य द्योत्यं नञ्द्योत्यम् इत्युक्तं। पक्षद्वयमस्ति, निपाताः वाचकाः इति एकः पक्षः, नैयायिकानां सह पक्षः अस्ति, पुनः अस्माकं वैयाकरणानां निपाताः द्योतकाः इति पक्षः। नञ् अपि निपातः, अतः नञ् अपि द्योतकः। द्योतकत्वं नाम स्वसम्बद्धार्थबोधकत्वम्। एवञ्च स्वेन सम्बद्धः, नञा सम्बद्धः, अब्राह्मण इत्यत्र नञ् आयिति, तेन सम्बद्धः भवति ब्राह्मणशब्दः। एवञ्च ब्राह्मणशब्दस्य यः अर्थः अस्ति, सः अर्थः बोध्यते एवञ्च नञ् इत्यनेन। कः अर्थः बोध्यते इत्युक्ते आरोपितब्राह्मणत्वान् इत्यर्थः बोध्यते। एवञ्च वस्तुतः तत्र पदे ब्राह्मणशब्दस्य आरोपितब्राह्मणः इत्यर्थः अस्ति, परन्तु स अर्थः सदा न प्रतीयते। अब्राह्मण इति अकार नञ् इत्यस्य नकारलोपेन जातः अकारः अस्ति तत्र समासे, तस्मिन् विद्यमाने एव आरोपितब्राह्मणः इति अर्थः बुध्यते। अतः नञ् तात्पर्यग्राहकः। तत्र ब्राह्मणशब्दः आरोपितब्राह्मण इत्यर्थे प्रयुज्यते इत्यत्र तात्पर्यं ग्राहयति। एवञ्च स्वसम्बद्ध अर्थबोधकत्वं, स्वेन सम्बद्धस्य शब्दस्य अर्थबोधकत्वं, यः अर्थः न सम्यक् प्रतीतः तस्य अर्थस्य बोधकत्वम्, अप्रसिद्धस्य अर्थस्य बोधकत्वम् अस्ति इति ज्ञातव्यं। पुनः
समासे नञ्अस्ति, समास भिन्नः, असमस्तः नञ्अस्ति, खडो नास्ति। तद्वत् खडो नास्ति अब्राह्मण इत्यादौ आरोबोधस्य सर्वानुभवविरुद्धत्वात् पक्षान्तरमाह। तत्र आरोपितत्वं सर्वत्र न बुध्यते। खडो नास्ति इत्यत्र खडस्य अभावः एव उच्यते। तद्वत् अब्राह्मण इत्यत्र अनुभवे अस्माकमस्ति, बोधानुभवे एवं भवति, ब्राह्मणभिन्नः इति। अब्राह्मणमानय इत्युक्ते ब्राह्मणमानय इति अर्थः भवति। अतः पक्षान्तरम् आह अभावो वा तदर्थोस्तु भाष्यस्य हि तदाशयात् विशेषणं विशेष्यो वा न्यायतस्तु अवधार्यताम्। अभावो वा तदर्थोस्तु, अत्र भूषणसारे एव कारिका दर्शिता। तदनन्तरं कारिकायाः अर्थः भूषणसारे विव्रियते। अभावो वा तदर्थोस्तु, तदर्थः नञर्थः अभावः वा अस्तु। लोके यथा प्रसिद्धं तथा अभावः नञर्थः। नञर्थः इत्युक्ते अर्थपदं द्योत्यत्ववाच्यत्वपक्षयोः साधारण्येन कीर्तनाय। तत्र अर्थपदं दत्तमस्ति, अभावो वा तदर्थोस्तु इति। अर्थपदस्य तत्र ग्रहणे किं प्रयोजनं? द्योत्यत्वं वा वाच्यत्वं वा उभयोः पक्षयोः अपि युज्यते। एवञ्च द्योत्यः अर्थः इति वा वाच्यः अर्थः इति वा उभयोरपि। एवञ्च वाच्यत्वमस्ति इति वदामः अपि अभावः तदर्थः। द्योत्यः अर्थः भवति तेषामपि अभावः तदर्थः नञर्थः। एवञ्च नञ्च द्योत्यो वा भवतु नञ् वाच्यो वा भवतु अभावः तदर्थः। तत्र भाष्यस्य प्रामाण्यं स्वीक्रियते। भाष्ये किम् उक्तं, महाभाष्यकारेण पतञ्जलिना किम् उक्तं तत् स्वीकृत्य वयं स्वीकुर्मः। भाष्यकारस्य वचनं सर्वेषामपि प्रमाणं भवति। तथा च नञ् सूत्रे महाभाष्यं नञ् इति समासविधायकसूत्रे महाभाष्यमस्ति निवृत्तपदार्थकः इति। नञ् निवृत्तपदार्थकः, निवृत्तं पदार्थः यस्य सः निवृत्तपदार्थकः। तत्र निपूर्वकवृद्धधातोः नपुंसके भावे कृतः इति सूत्रेण कृतप्रत्ययः। एवञ्च नपुंसके भवति निवृत्तमिति। एवञ्च कः अर्थः? एवञ्च नपुंसकलिङ्गे एव भवति अत्र निवृत्तमिति। न तु कर्तरि कृतः परन्तु भावे कृतः, भावे। एवञ्च निवृत्तशब्दस्य अभावे इत्यर्थः, अभावार्थकः इत्यर्थः। अन्ये तु निवृत्तः पदार्थो यस्मिन् इत्यर्थः इति व्याख्यानं कुर्वन्ति। तद्विषये अत्र उच्यते, तत् खण्डनाय उच्यते। यत्तु निवृत्तः पदार्थो यस्मिन् इत्यर्थः सादृश्यादिना अध्यारोपितब्राह्मण्याः क्षत्रियादयो अर्थ यस्येति अर्थ इति कैयटः तन्न। कैयटस्य मतं भवति सः नपुंसके भावे कृतः इति न चिन्तयति, कर्तर्थे कृतः इति चिन्तयित्वा स वदति निवृत्तः पदार्थः यस्मिन्, निवृत्तः पदार्थः यस्मिन् इति एव स्वीकरोति। निवृत्तः पदार्थः तत्र पदार्थशब्दस्य वस्तु इत्यर्थः, पदस्य अर्थः। एवञ्च पदस्य अर्थः ब्राह्मणादिपदस्य अर्थः। सः निवृत्तः
एवञ्च तस्य शब्दस्य अर्थः गच्छति अपगच्छति एवम् अर्थं स्वीकृत्य एवं तर्हि कः अर्थः आगच्छति सादृश्येन सादृश्यं तस्य कश्चन अस्ति ब्राह्मणेन एवञ्च ब्राह्मण्यं तत्र ब्राह्मण्यं ब्राह्मणस्य यः भावः अस्ति तादृशभावः अन्यस्मिन् दृश्यते एवञ्च सादृश्यात् अध्यारोपितब्राह्मण्याः अध्यारोपितं ब्राह्मण्यं येषां ते अध्यारोपितब्राह्मण्याः अध्यारोपितब्राह्मण्याः इत्युक्ते क्षत्रियादयः अर्थाः इति एवं तत्र क्षत्रियादयः एव ब्राह्मणसादृश्येन एवं व्यवहारादिना अथवा स्वभावेन ब्राह्मणसदृशाः सन्ति ब्राह्मणभिन्नाः तेषु एव अब्राह्मणशब्दः प्रयोक्तुं शक्यते अतः अध्यारोपितब्राह्मण्याः क्षत्रियादयः अर्थाः यस्य इति कैयटः वदति तन्न कैयटस्य तादृशं वचनं न उचितम् आरोपितब्राह्मण्यस्य क्षत्रियादेर्नवाच्यत्वात् एवञ्च आरोपितब्राह्मण्यस्य क्षत्रियादेः क्षत्रियादेः नञः वाच्यत्वं नास्ति नञः वाच्यत्वं नास्ति नञवाच्यत्वमेव अस्ति यदि नञ्वाच्यत्वं क्षत्रियादेः ब्राह्मण्यस्य क्षत्रियादेः स्यात् तर्हि एवञ्च सादृश्यस्यापि वाच्यतापत्तिः सादृश्येन वयं निर्णयं कुर्मः अध्यारोपः कस्मात् भवति सादृश्यात् एवं तर्हि सादृश्यस्यापि वाच्यतापत्तिः तादृशदोषः न केवलं सादृश्यस्य नञ् प्रयोगे ये अर्थाः अवगम्यन्ते तेषां सर्वेषामपि तत्र नञ् वाच्यत्वं स्यात् तद् न इष्टम् इदानीम् अन्ये केचन अर्थाः नञ्ज्योत्याः उक्ताः भवन्ति तेषां प्रदर्शनम् अत्र भवति अतः भूषणसारे उच्यते यत्तु तत्सादृश्यम् अभावश्च तदन्यत्वं तदल्पता अप्राशस्त्यं विरोधश्च ननर्थाः षट् प्रकीर्तिताः इति पठित्वा अब्राह्मणः अपापम् अनश्वः अनुदरा कन्या अपशवो वा अन्ये गोष्वेभ्यः अधर्म इत्युदाहरन्ति तत्तु आर्थिकार्थम् अभिप्रेत्येति स्पष्टम् अन्यत्र तत्सादृश्यम् अभावश्च तदन्यत्वं तदल्पता अप्राशस्त्यं विरोधश्च ननर्थाः षट्प्रकीर्तिताः इति अर्थाः उक्ताः तत्र तत्सादृश्यम् इत्यस्य उदाहरणं ब्राह्मणेन सदृशः अब्राह्मणः ब्राह्मणसदृश इत्यत्वे अब्राह्मण इति प्रयोगः तत्र सादृश्यार्थे नञ् इति एवं व्याख्यानं कुर्वन्ति ते परन्तु सः अर्थः कथं भवति इत्येव अस्माकं मतं वयम् आरोपितत्वमेव तत्र नञः अर्थं स्वीकुर्मः अतः अस्माकम् आरोपितब्राह्मणत्वानेव अब्राह्मणः पुनः आर्थिकार्थम् अर्थात् निर्वृत्तः अर्थः एव आर्थिकार्थः सः मानसः भवति इति पूर्वमेव उक्तम् एवं मनसा विचिन्त्य एव अर्थं वयं स्वीकुर्मः ब्राह्मण आरोपितब्राह्मणत्वान् अब्राह्मणः इति तत्र
मनसा चिन्त्य वयं चिन्तयामः ब्राह्मणसदृश इति। ब्राह्मणसदृशः अब्राह्मणः। पुनः अपापम् इति व्यवहारः। अभावः पापस्य अभावः अपापम् इति। तद्वत् अनश्वः तदन्यत्वम् अश्वात् भिन्नः अनश्वः एवञ्च न अश्वः अनश्वः अर्थात् अश्वभिन्नः इति अर्थः सिद्ध्यति। तदल्पता अनुदरा कन्या। विग्रहवाक्ये तु न विद्यते उदरं यस्याः सा अनुदरा। कः अर्थः? अल्पोदरा कन्या एवञ्च कन्यायाः सौन्दर्यवर्णनाय उक्तं सौन्दर्यप्रदर्शनाय उक्तम् अनुदरा कन्या अल्पोदरा कन्या इति। अल्पोदरा कन्या इत्यर्थे अनुदरा इति। तत्र अनिति नञ् ननः अर्थः अल्पत्वमिति चिन्तयन्ति, परन्तु तत्रापि आरोपितम् उदरत्वं तत्र उदरशब्दस्य तादृश उदरं यस्याः नास्ति न विद्यते उदरं यस्याः सा कन्या इति एव अर्थः स्वीकर्तव्यः। एवम् आरोपित उदरत्ववती एव कन्या भवति। आरोपित उदरवती एव कन्या भवति। एवञ्च ततः सिद्धः अर्थः अल्पोदरा इति। एवञ्च अल्पत्वम् आर्थिकार्थः। तद्वत् अपशवः अन्ये गोष्वेभ्यः गोभ्यः अश्वेभ्यश्च अन्ये पशवः अपशवः। पशुः इत्युक्ते गौः अपि पशुः भवति, अश्वः अपि पशुः भवति। तद्भिन्नाः सिंहः गजः गर्दभः एते सर्वे अपि पशवः। परन्तु यागे उपयुज्यमानाः पशवः गावः अश्वाश्च। एवञ्च अपशवः इत्यस्य अप्रशस्ताः पशवः। अप्रशस्ताः पशवः अपशवः। कस्मात् अप्रशस्ताः? यागेन उपयुक्ताः इति कारणेन अप्रशस्ताः। तत्रापि अप्राशस्त्यं नञर्थः नास्ति, नञर्थः आरोपितत्वमेव, परन्तु तस्मादर्थात् पुनः सिद्धः अर्थः आर्थिकार्थः अप्राशस्त्यं तत्र। पुनः अधर्मः इति धर्मस्य विरुद्धः अधर्मः, धर्मविरोधी अधर्मः। एवञ्च विरोधः अपि अर्थः नञ्योगे द्योत्यते, परन्तु तत्रापि आरोपितधर्मत्वानेव अधर्मः। पुनः तत्र धर्मविरुद्धः इति अर्थः कथं लभ्यते? आर्थिकार्थः अर्थात् जातः, अर्थात् पश्चात् मनसा कल्प्यमानः अर्थः इति। पुनः कारिकायां विशेषणं विशेष्यो वा न्यायतः तु अवधार्यताम् इति। विशेषणमिति विशेषणं भवतु ननर्थः विशेषणं भवतु कुत्र? प्रतियोगिनी। प्रतियोगिपदमस्ति, तस्मिन् प्रतियोगिपदे विशेषणं भवति।
तथा च सर्वपदे सर्वनामसंज्ञा अनेकमन्यपदार्थे सेव्यते अनेकया सन्नतावाङ्गया इत्यादौ एकशब्दार्थप्राधान्यात् एकवचननियमः। अब्राह्मण इत्यादौ उत्तरपदार्थप्राधान्यात् तत्पुरुषत्वम्। अत्वं भवसि अनहं भवामि इत्यादौ पुरुषवचनादिव्यवस्था च उपपद्यते। अन्यथा त्वदभावो मदभाव इतिवत् अभावांशे युष्मदस्मदोः अन्वयेन युष्मत् सामानाधिकरण्यस्य तिंसु असत्वात् तत्पुरुषव्यवस्था न स्यात्। तिंसु असत्वात् पुरुषव्यवस्था, तत्पुरुषव्यवस्था न पुरुषव्यवस्था न स्यात्। एवञ्च मध्यमपुरुषः उत्तमपुरुषः इत्यादि व्यवस्था न स्यात्। अस्मन्मते च भेदप्रयोगत्वाभिन्नाश्रयिका भवनक्रिया इत्यन्वयात् सामानाधिकरण्यं न अनुपपन्नम् इति भावः। सर्वपदे सर्वनामसंज्ञा एवञ्च तत्र आरोपितत्वं नञ् ज्योत्यः अर्थः आरोपितत्वं वा अभावो वास्तु प्रतियोगिनी विशेषणं भवति। एवञ्च सर्वपदे सर्वनामसंज्ञातः भवति। सर्वपदे सर्वनामसंज्ञा अनेकम् अन्यपदार्थे एवञ्च बहुव्रीहि प्रकरणे अनेकमन्यपदार्थे इत्यस्ति अनेकशब्दः प्रयुक्तः अस्ति। तत्र अनेक इत्यत्र एकशब्दस्य प्राधान्यमस्ति। एकशब्दस्य एवम् अनेकं प्रथमान्तं तत्र अनेकं प्रथमान्तम् अनेकं सुबन्तं तच्च प्रथमान्तमिति वयम् अन्यथा व्याख्यानं कुर्मः। एवम् अनेकं प्रथमान्तम् अन्यपदस्य अर्थे समस्यते बहुव्रीहिः। पुनः सेव्यते अनेकया सन्नतापाङ्गया। शिशुपालवधे माघस्य शिशुपालवधे एकं पद्यमस्ति। वर्जन्त्या जनैः सङ्गम् एकान्ततः स्तर्कयन्त्या सुखं सङ्गम् एकान्ततः योषयैव स्मरान् आसन्नतापाङ्गया सेव्यतेनेकया सन्नतापाङ्गया इति माघे शिशुपालवधे। तत्र एकैकस्य विवरणं पश्यामः। एकशब्दार्थप्राधान्यात् एकवचननियमः। सर्वपदे सर्वनामसंज्ञा भवति असर्व इत्यत्र। तद्वत् अनेकमन्यपदार्थे इत्यत्र एकवचनस्य तत् उत्तरपदार्थप्राधान्यात् एकवचननियमः। अब्राह्मण इत्यादौ उत्तरपदार्थप्राधान्यात् तत्पुरुषत्वम्। अत्वं भवसि अनहं भवामि इत्यादौ पुरुषवचनादिव्यवस्था। अत्वं भवसि त्वद्भिन्नः अत्वं त्वद्भिन्नः इत्यर्थः। तर्हि कथं भवसि इति तिङन्तप्रयोगः। तादृशतिङन्तप्रयोगार्थं तत्र त्वत्पदार्थे विशेषणं भवति नञर्थः। एवञ्च आरोपितत्वं तत्र विशेषणं भवति। एवञ्च तत्पुरुषे उत्तरपदार्थप्राधान्यं भवति। तद्वत् नञ्समासेपि उत्तरपदार्थप्राधान्यं भवति। अतः तत्र पुरुषव्यवस्था वचनव्यवस्था च। त्वं भवसि इत्यत्र यथा मध्यमपुरुषः एकवचनं च तद्वत् अत्वं भवसि इत्यत्रापि मध्यमपुरुषः एकत्वम् एकवचनं च।
अनहं न अहम् अनहं मद्भिन्नः इति अर्थं वयं स्वीकुर्मः। मद्भिन्नः इति तर्हि मद्भिन्नः भवति इति प्रयोगः स्यात्। त्वद्भिन्नः तर्हि त्वद्भिन्नः भवति इति प्रयोगः। परन्तु नञ्समासे कृते अत्वं भवसि अनहं भवामि इत्यादयः प्रयोगाः। एवञ्च तत्र अनहं भवामि इत्यत्र उत्तमपुरुषः एकवचनं। तादृश तत्र पुरुषवचनादिव्यवस्था उपपद्यते। कस्मात्? उत्तरपदार्थस्य प्राधान्यात्। उत्तरपदार्थे नञ् द्योत्यस्य अर्थस्य विशेषणत्वेन अन्वयात् समासस्य उत्तरपदार्थप्राधान्यम् एवञ्च उत्तरपदार्थस्य रीत्या तत्र पुरुषव्यवस्था वचनव्यवस्था च। अन्यथा त्वदभावो मदभाव इतिवत् अभावांशे युष्मदस्मोलोः अन्वयेन युष्मत्सामानाधिकरण्यस्य तिङ्क्षु असत्त्वात् पुरुषव्यवस्था न स्यात्। यदि अभावः भवति तर्हि अर्थः अत्वं नाम त्वदभावः इति वा त्वद्भिन्नः इति वा तर्हि तद्वत् अनहमित्यस्य मदभाव इति वा मद्भिन्न इति वा अर्थस्तर्हि अभावांशे युष्मदस्मदोः युष्मदस्मदोः इदानीम् अन्वयः तत्र भवति। परन्तु क्रियापदेन तिङर्थेन अन्वयः न स्यात्। तिङर्थेन अन्वये सत्येव तिङर्थ कारके अन्वये सति अभेदान्वये सत्येव तत्र पुरुषव्यवस्था वचनव्यवस्था च क्रियते। इदानीं अत्वं भवसि इत्यत्र तिङर्थ कर्तरि एव अत्वं पदार्थस्य अन्वयः अपि च तत्पदार्थ एव इति कृत्वा तत्पदार्थस्य प्राधान्यं तद् कृत्वा तत्र सामानाधिकरण्यं भवति तिङर्थेन इति कृत्वा पुरुष व्यवस्था भवत्येव। अस्मन्मते च भेदप्रतियोगित्वा भिन्नाश्रयिका भवनक्रियेति अन्वयात् सामानाधिकरण्यं न अनुपपन्नम् इति भावः। पूर्वोक्तरीत्या तत्र सामानाधिकरण्यं न अनुपपन्नं सामानाधिकरण्यम् अस्ति एव इति आशयः। तत्र विशेषणं भवति ननर्थः नञ्ज्योत्यः अर्थः प्रतियोगिनी। तद्वत् कारिकायां विशेषो वा इत्युक्तं तत्रापि प्रतियोगिनी इति शेषः। अयं भावः पूर्णसारः इदानीम् उच्यते। अयं भावः गौणत्वेपि नञ् समासे एतत्तदोः सुलोपो अकोरनञ् समासो हलि इति ज्ञापकात् सर्वनामसंज्ञा नानुपन्ना। असः शिवः इत्यत्र सुलोपवारणाय अनन्यसमासः इति विशेषणं न च तत्र तच्छब्दस्य सर्वनामता अस्ति गौणत्वात्। अकोरित्यगत्सहितव्यावृत्त्या सर्वनाम्नोरेव तत्र ग्रहणलाभात्। तथा च अनन्यसमास इति ज्ञापकं सुवचम्। एतत्तदोः सुलोपो अकोरनन्यसमासे हलि इति ज्ञापकमस्ति। एतत्तदोः सुलोपः एषः सः इत्यत्र सुलोपः भवति तत्र अनन्यसमासे विद्यमान एतच्छब्दात् परस्य तच्छब्दात् परस्य च सुलोपः भवति। तत्र
अककारयोः एतत्तदोः सुलोभः। ककारः कुत्र भवति? ककारः अकच् प्रत्यये भवति। अव्ययसर्वनाम्नाम् अकच् प्राक्तेः। एवञ्च एषः अनिकम्पनीयः, अनिकम्पनीयाद्यर्थेषु एषः इत्यत्र अकच् भवति तर्हि एषकः। अनिकम्पनीयः सः सकः इत्यादि तत्र तादृश अकच् यत्र नास्ति तत्र एतच्छब्दात् परस्य सुप्रत्ययस्य हलिपरे लोपः। परन्तु तत्र अकोः इत्युक्ते एषकः सकः इत्यादिषु तत्र तत्र विद्यमानस्य सुप्रत्ययस्य हलि लोपः नास्ति। तद्वदेव तत्र उक्तम् अनन्यसमासे इत्यपि उक्तम्। अनन्यसमासे इत्युक्ते असः इति भवति तर्हि असः इति वा अनेशः इति वा भवति, तत्र सुलोभवारणाय अनन्यसमासे इति विशेषणमस्ति। इदानीं नञ्समासे एतच्छब्दस्य तच्छब्दस्य वा अर्थस्य प्राधान्यं नास्ति तर्हि तत्र सुलोभः न प्राप्नुयात्। केवलम् एतत्तदोः सुलोभो अकोः इत्येव वक्तव्यम्, अनन्यसमासे इति न वक्तव्यं। परन्तु अनन्यसमासे इति उक्तं। यदि तत्र उत्तरपदार्थप्राधान्यं नास्ति तर्हि नञ्समासस्य सर्वनामत्वं नास्ति इति कृत्वा नञ्समासस्य एतत् इति एतच्छब्दार्थत्वं नास्ति, तद्वत् तत्पदार्थत्वं च नास्ति इति कृत्वा तत्र सुलोभः न प्राप्नोति। परन्तु सूत्रकारेण अनन्यसमासे इति उक्तम्। अतः ज्ञापकं भवति नञ्समासेपि उत्तरपदार्थस्य प्राधान्यमस्ति, नञर्थस्य प्राधान्यं नास्ति इति। तदेव तत्र भूषणसारे प्रतिपादितं, पूर्वमपि पठितम्। असः शिवः इत्यत्र सुलोभवारणाय अनन्यसमास इति विशेषणम्। असः शिवः इत्यत्र इदानीं विसर्गः अस्ति, असः इति तत्र सुप्रत्ययस्य विसर्गः, सुप्रत्ययस्य लोपः नास्ति, अतः एव असः शिवः इति। तत्र सुलोभवारणाय अनन्यसमास इति विशेषणं, न च तत्र तच्छब्दस्य सर्वनामता अस्ति गौणत्वात्। तत्र तच्छब्दस्य सर्वनामता नास्ति यदि गौणत्वं स्वीक्रियते तर्हि अगोरित्यगच् सहितव्यावृत्त्या सर्वनाम्नोरेव तत्र ग्रहणालाभात्। अगोरिति कथनेन अककारयोः इति कथनेन तत्र सर्वनाम्नोरेव एतत्तदोः सुलोभः हलि इत्यर्थः भवति। एवञ्च तत्र गौणत्वम् अस्ति इति कारणेन सर्वनामत्वं न स्यात्। तथा च अनन्यसमासे इति ज्ञापकम्। एवञ्च तादृशरीत्या विचारे कृते व्यर्थं भवति। व्यर्थं स ज्ञापयति किं नञ्समासेपि उत्तरपदार्थस्यैव प्राधान्यं। तत्र तच्छब्दस्य प्राधान्यमस्ति, एतच्छब्दस्य च प्राधान्यमस्ति। अतः ततः परस्य सुप्रत्ययस्य हलिलोपः
प्राप्नुयात् तद्बाधनाय एवमुक्तं। पुनः अनेकमन्यपदार्थे इत्यादौ एकवचनं विशेष्यानुरोधात्। शुभामन्त्रे पराङ्गवत्सरे इत्यतो अनुवर्तमानं सुब्ग्रहणं विशेष्यम् एकवचनान्तमेव। अनेकमन्यपदार्थे सूत्रे शुभामन्त्रे पराङ्गवत्सरे इति सूत्रात् सुप् इति अनुवर्तते। सुप् सुबन्तं प्रत्ययग्रहणे तदन्ताः ग्राह्याः। अतः सुबन्तम् अनेकम् इति एकवचनं कस्मात् सुप् इति एकवचनं तत्र अस्ति इति कारणेन विशेष्यम् एकवचनान्तम् एव तत्र। किञ्च अनेकशब्दात् द्विवचनोपादाने बहूनां बहुवचनोपादाने द्वयोः बहुव्रीहिर्न सिद्ध्येत् इति सूत्रं विधीयते। तत्र सूत्रे अनेकमन्यपदार्थे इति अनेकशब्दे एकत्वम् एकवचनं परित्यज्य द्विवचनम् अथवा बहुवचनं स्थाप्येत् तर्हि द्विवचनं तर्हि बहूनां तत्र बहुव्रीहिः न स्यात्। तद्वत् बहुवचनोपादाने कः दोषः? बहुवचनोपादाने द्वयोः बहुव्रीहिः न सिद्ध्येत्। परन्तु बहुव्रीहिः द्वयोः अपि भवति, बहूनामपि भवति। एवं तर्हि कथं साधयितुं शक्यते? उभयसङ्ग्रहाय एकवचनम् एवञ्च द्वयोः अपि बहुव्रीहिः स्यात्, द्वयोः पदयोः अपि बहुव्रीहिः स्यात्, बहूनां पदानामपि बहुव्रीहिः स्यात् इत्यभिप्रायेण तत्र एकवचनं। तत्र जात्यभिप्रायम् एवञ्च एकवचनं तर्हि एकस्य बहुव्रीहिः न भवति, समासः। तर्हि एकशब्देन कथं द्वयोः बहूनां च ग्रहणं भवति इत्युक्ते जात्यभिप्रायम् एकत्वम् औत्सर्ग्यम् इति स्वीकुर्मः। पुनः सेव्यते अनेकया इत्यत्रापि अनेकया योषया। वर्जयन्त्याजने सङ्गमे कान्ततस्तर्कयन्त्या सुखं सङ्गमे कान्ततः योषयैव स्मरासन्नता वङ्गया सेव्यते अनेकया सन्नता वङ्गया इति माखस्य शिशुपालवते अस्ति। तत्र सेव्यते अनेकया इत्यत्र कथम् एकया इति योषया इति विशेषानुसारेण तत्र विशेषानुरोधात्। पुनः प्रत्येकं सेवना अन्वे बोधनाय च एकवचनम्। एकवचनं किमर्थं? प्रत्येकं योषया सेव्यते। योषा नाम स्त्री, एवञ्च प्रत्येकं स्त्रिया सेव्यते इत्यर्थबोधनाय अपि तत्र एकवचनं। विशेष्ये योषया इति एकवचनमस्ति। अतः अनेकया इत्यत्रापि एकवचनं भवति। न तु उत्तरपदार्थप्राधान्यप्रयुक्तम्। अनेकया इत्यत्र उत्तरपदार्थस्य प्राधान्यबोधनाय नास्ति। एवञ्च बहवः योषाः सन्ति, तत्र बहुभिः योषाभिः प्रत्येकं सेव्यते इत्यपि एकशब्देन ज्ञायते। अतः एव तत्र अनेकया इत्यत्र एकवचनं दत्तमस्ति, अनेकया। पुनः
अत एव पतन्त्यनेके जलधेरिवोर्मेः इत्यादिकमपि सूपपादम्। पतन्त्यनेके जलधेः इवोर्मेः, जलधेः ऊर्मेः इव अनेके वीराः पतन्ति इति काव्ये अस्ति। तत्रापि अनेके इत्यत्र बहुवचनं कथं साधनीयमित्युक्ते ऊर्मेः अनेके ऊर्मेः इव विशेष्ये एव अनेकशब्दस्य अन्वयः एवञ्च विशेषणम् एवञ्च विशेषणानुरोधात् अनेकशब्दे बहुवचनम् इति उपपादयितुं शक्यते। अत्वं भवसीत्यादौ युष्मदस्मदोः तत्भिन्ने लक्षणा नञ्द्योतकः। अत्वमित्यत्र कथं त्वद्भिन्नः इति अर्थः भवति। अत्वमित्यस्य वाक्यार्थः न तत्र अत्वमित्यस्य उत्तरपदभूतस्य युष्मच्छब्दस्य त्वद्भिन्ने लक्षणा नञ्द्योतकः। तथा च भिन्नेन युष्मदर्थेन तिङः सामानाधिकरण्यात् पुरुषव्यवस्था। तत्र वस्तुतः युष्मच्छब्दः भवति, तेन युष्मच्छब्देन तिङर्थस्य सामानाधिकरण्यमस्ति। अतः तत्र मध्यमपुरुषैकवचनम् इति पुरुषव्यवस्था सिद्ध्यति। केवलं द्योतकः नञ् लक्षणा भवति। तत्र लक्षणां स्वीकृत्य त्वद्भिन्न अभिन्नाश्रयिका भवनक्रियेति शब्दबोधः। अत्वं भवसि इत्यत्र त्वद्भिन्न अभिन्नाश्रयिका भवनक्रिया इति शब्दबोधः। एवञ्च त्वं पचसि इत्यत्र न त्वं पचसि इत्यत्र तत्र न त्वं पचसि न त्वं पचसि एवञ्च न त्वं पचसि इत्यत्र तदभन्याश्रयकपाकानुकूलभावना अभावः, भावनायाः अभावः तत्र नञ् इत्यस्य असमस्तः नञ् भवति। तस्य भावनायां विशेषत्वेन अन्वयः एवञ्च तदभिन्नाश्रयकपाकानुकूलभावना अस्ति, तस्य भावनायाः अभावः अत्र अर्थः। खडो नास्ति इत्यत्र खडाभिन्नाश्रयक अस्तित्वाभावः, खडाभिन्नाश्रयसत्ताभावः इति रीत्या बोधः। असमस्तनञः क्रियायामेव अन्वयबोधात्। असमस्तस्य नञः क्रियायामेव अन्वयः एवञ्च क्रियायाः अभावः तत्र अर्थः। स च अभावो अत्यन्ताभावः, अत्यन्ताभावत्व अन्योन्याभावत्वादिरूपेण शक्यः। अभावः अस्ति, अभावः अत्यन्ताभावत्वेन वा अन्योन्याभावत्वेन वा शक्यः। किं कारणं तत्तद्रूपेण बोधात्। अत्र खडो नास्ति इति तर्हि तत्र अस्मिन् स्थाने खडस्य अत्यन्ताभावः। खडो न पटः इत्यत्र खडपटयोः अन्योन्याभावः एवञ्च अत्यन्ताभावो वा अन्योन्याभावो वा तत्र नञ्द्योत्यः। एवं नञर्थः अत्र प्रतिपादितः एवं नञर्थनिर्णयः अत्र समाप्तः।